ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀರುದ್ರ ಪ್ರಶ್ನಃ. ಓಂ ಓಂ ನಮೋ ಭಗವತೆ ರುದ್ರಾಯ. ಓಂ ನಮಸ್ತೆ ರುದ್ರಮನ್ಯವ ಉತೋತ ಇಷವೇ ನಮಃ. ನಮಸ್ತೆ ಅಸ್ತು ಧನ್ಮನೆ ಬಾಹುಭ್ಯಾಮುತ ತೇ ನಮಃ. ಜಾತ ಇಷಃ ಶಿವತಮಾ ಶಿವಂ ಬಭೂವ ತೇ ಧನುಃ. ಶಿವಾಶರವ್ಯಾ ಜಾತವತ ಜಾನೋ ರುದ್ರಮೃಡಜಾ. ಜಾತೆ ರುದ್ರಶಿವಾ ತನೂರಘೋರಾ ಪಾಪಕಾಶಿನಿ. ತಜಾನಸ್ತನುವಾಶन्तಮಜಾ ಗಿರಿಶन्ताभिचाकशीः. यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे. शिवाङ्गिरित्रताम् कुरु माहि गुंसीः पुरुषम् जगत्. शिवेन वचसा त्वा गिरिशाच्छावदामसि. यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्. अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्. अहीगश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः. असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः. ये चेमागुम् रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुम् हेड ईमहे. असौ यो वसर्पति नीलग्रीवो विलोहितः. उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः. उतैनम् विश्वाभूतानि सदृष्टो मृडजातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे. अथोजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः. प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम्. याश्च ते हस्त इषवः पराता भगवो वप. अवतत्यधनुस्त्वगुम् सहस्राक्षशते शुधे. निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव. विज्जन्धनः कपर्दिनो विशल्यो बाणवागुम् उत. अनेशन्नस्येष वाभुरस्य निषङ्गतिः. याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः. तयास्मान् विश्वतस्त्वमयक्ष्मजा परिभुजा. नमस्ते अस्त्वायुधाजानातताय धृष्णवे. उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने. परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः. अथोज इषधिस्तवारे अस्मन्निधेहितम्. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये. नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये. नमो नमः सस्पिञ्जराजत्विषीमते पथीनाम् पतये. नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये. नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये. नमो नमो भवस्य हेत्यै जगताम् पतये. नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये. नमो नमः सूताय हन्त्याय वनानाम् पतये. नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये. नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम्
पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय न्यूयाधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सृकाविभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानाम् पतये नमो नम उष्णीषिणे गिरिचराजकुलुञ्चानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रगंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्रिजाय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रिजाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय च शुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेच
युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रिजाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीजसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मजोभवे च नमः शङ्कराय च मजस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशत्याय च नमोपगुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वह्किदिकेभ्यो देवानागुंहृतजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मारोमो येषाम् किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागुम् रुद्राय तवसे कपर्दिने क्षजद्वीराज प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मजस्कृधि क्षजद्वीराज नमसा विधेमते यच्छम् च जोश्च मनुराजचे पिता ततश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानो वधेः पितरम् मोतमातरम् प्रजामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीरहविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषग्ने क्षजद्वीराज सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतम् गर्तसतम् युवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तुपरित्वेषस्य दुर्मतिरघाजोः अवस्थिरामघवद्भ्यस्तनुष्वमीध्वस्तोकायतनजाज मृडजा मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधातकृत्तिम् वसान आचर पिनाकम् बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः
जास्ते सहस्रगम् हेतजोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीना मुखाकृधी सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुम् सहस्रजो जने वधन्मानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठा दिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षय ऐलभृतायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रजो दने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिविजेषामन्नम् वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडजन्तु ते जन्विष्मोजश्च नो द्वेष्टितम् वोजम्भे दधामि त्र्यम्बकै यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीजमामृतात् यो रुद्रो अग्नौ यो अप्सुजवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हिजस्विषः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः जेते सहस्रमयुतम् पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व सदाशिवो ॐ शान्तिः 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 ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ चमकप्रश्नः ॐ अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तम् च म आधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे जैष्ठ्यम् च म आधिपत्यम् च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे
धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च वृद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मजश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे सीरं च मे लजश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भजं च मे सुगं च मे शजनं च मे सूषा च मे सुदिनं च मे ऊरुक्ष मे सोनृता च मे पजश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जयित्रं च म औद्भिद्यं च मे रजिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूजश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूजवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे पृजङ्गवश्च मे नव